हरि ओम् नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः सप्तमं दिनम्। अस्मिन् प्रकरणे उपदेश अजानुनासिके इति हलन्त्यं तस्य लोपः आदर्शनं लोपः चतुर्णाम् अध्ययनम् अत्र भवति। पुनः अन्येषाम् इत्संज्ञा विधायकानां सूत्राणाम् अध्ययनं वयम् अग्रिमेषु प्रकरणेषु वयं पठिष्यामः अग्रे। इदानीं तत्र प्रथमं सूत्रं भवति हलन्त्यम् इति सूत्रं प्रथमम्। एतत् सूत्रं इत् संज्ञा विधायकं सूत्रं भवति। इत्युक्ते अनेन सूत्रेण केषां वर्णानाम् इत् संज्ञा भवति इति ज्ञानं हलन्त्यम् इत्यनेन सूत्रेण भवति। अत्र यथा पूर्वं वयं पदविग्रहं पश्यामः, अनन्तरम् अर्थं ज्ञात्वा अस्य उदाहरणं किम् अस्ति, पुनः कथं अस्य सूत्रस्य प्रसक्तिः भवति इति वयम् अग्रे ज्ञास्यामः। अत्र उदाहरणम्, अत्र पदच्छेदः भवति हल् इति एकं पदम्, अन्त्यम् इति एकं पदम्। अत्र पदद्वयं वर्तते, हल् इति एकम्, अन्त्यम् इति अपरं पदम्। तत्र आवरणे 1-1 इति दत्तमस्ति। तत्र प्रथमाविभक्ति एकवचनम् इति अर्थः, पुनः अन्त्यम् इत्यत्र अपि प्रथमाविभक्ति एकवचनम्। तत्र सूत्रपठने विभक्तिज्ञानं वचनज्ञानस्य अपेक्षा विभक्तेः ज्ञानं तु अत्यावश्यकं भवति। तत्र का विभक्तिः वर्तते इति अस्माभिः निश्चयेन ज्ञातव्यम्। अतः अल् अन्त्यम् इत्यत्र पदद्वयमपि प्रथमाविभक्त्याः एकवचनरूपम् इति ज्ञातव्यम्। पुनः अत्र हलन्त्यम् इत्यत्र अनुवृत्तिः भवति। अनुवृत्ति नाम पूर्वतनसूत्रात् कानिचन पदानि अत्र आनीयन्ते। किमर्थं? तत्र अर्थपूर्णार्थं वा नो चेत् किञ्चित् तत्र यत् तत्र सम्यक् न उक्तं तद् पूर्वतनसूत्रात् अत्र आनीय अत्र उपस्थाप्यन्ते। अत्र अनुवृत्तिः अत्र का अनुवृत्तिः भवति चेत् अत्र उपदेशे अजानुनासिकः इत् इत्यस्मात् सूत्रात् उपदेशे इति एकं पदम्, इत् इति अपरं पदम्, एवं पदद्वयम् अत्र अस्मिन् सूत्रे योज्यते इति ज्ञातव्यम्। अतः यद्यपि सूत्रं हलन्त्यम् इति पदद्वयं भवति, तथापि उपदेशे इत् हल् अन्त्यम् एवं पदचतुष्टयम् इति एव चिन्तनीयम्। तथैव सूत्रप्रकारः कीदृशम् इदं सूत्रम् इति चेत् संज्ञासूत्रं भवति। अत्र अनेन सूत्रेण का संज्ञा भवति? इत् इति संज्ञा भवति। अतः इदं सूत्रं संज्ञासूत्रं भवति। पुनः अनुवृत्तिसहितं पूर्णसूत्ररूपं किं भवति इति चेत् उपदेशे अन्त्यं हल् इत् पुनः स्यात् इति अध्याहारः क्रियते। सर्वदा सूत्रेषु क्रियापदानि न दृश्यन्ते। अत्र अस्ति भवतु तथा न दृश्यन्ते, अस्माभिः क्रियापदानि अध्याह्रियन्ते। अतः अत्र स्यात् इति अध्याह्रियते। अतः सम्पूर्णं सूत्रं कथं भवति? उपदेशे अन्त्यं हल् इत् स्यात् एवं सम्पूर्णं वाक्यरूपेण सूत्रस्य अर्थः भवति। इदानीं कथं वयं जानीमः उपदेशे इत्यस्य एव अनुवृत्तिः भवति, इत् इत्यस्य एव अनुवृत्तिः भवति, किमर्थम् अजानुनासिकः इत्यस्य अनुवृत्तिः किमर्थं न भवति इति चेत् तत्र इदानीं वयं ज्ञातुं न शक्नुमः। प्राथमिकस्तरे व्याख्यां दृष्ट्वा एव कस्य अनुवृत्तिः भवति इति ज्ञातुम् इदानीं शक्नुमः। परन्तु यदि वयं अन्तः गत्वा गभीरं पश्यामः तदानीं स्वयं ज्ञातुं शक्नुमः अग्रे। अतः अत्र पूर्णसूत्रं किं भवति? उपदेशे अन्त्यं हल् इत् स्यात् इति पूर्णसूत्रं भवति। स्यात् इति वयं त्यजामः, अध्याहारः एव। इदानीं प्रतिपदं वयम् अर्थं ज्ञास्यामः। अत्र हल् जानीमः, व्यञ्जनस्य अपरं शास्त्रीयं नाम भवति हल्। अत्र शास्त्रीयसंज्ञा हल् इति भवति। अत्र प्रायशः भवन्तः जानीयुः माहेश्वरसूत्रेषु हयवरत् इत्यस्मात् आरभ्य हल् इति अन्तिमं सूत्रं यावत् ये वर्णाः यानि व्यञ्जनानि तत्र भवन्ति तानि सर्वाणि हल् इति तेषां व्यवहारः भवति इति ज्ञातम्। अतः व्यञ्जनम् इति तस्य अर्थः। अत्र सर्वाणि व्यञ्जनानि तत्र भवन्ति।
अत्र पुनः हल् इति कथं तत्र नामकरणं भवति तद् अग्रे वयं पठिष्यामः। परन्तु तत्र हल् इत्युक्ते व्यञ्जनम् इति स्वीकरणीयं। पुनः अन्त्यम्, अन्ते भवम् अन्त्यम् इत्युक्ते यत् अन्ते अस्ति तद् अन्त्यम् इति उच्यते। द वन् विच् इस् एक्सिस्ट् इन् द लास्ट् इस् अन्त्यम्। पुनः इत् इति संज्ञा। सो व्यञ्जनम् अन्त्यम् इति हल् इत्यस्य विशेषणं भवति। इत्युक्ते अन्ते विद्यमानं व्यञ्जनम् इत् भवति, इत् स्यात् इत्युक्ते भवति। तो अन्ते विद्यमानं व्यञ्जनम् इत् भवति इत्युक्ते अन्ते विद्यमानं व्यञ्जनम् इत् संज्ञकं भवति इत्युक्ते तस्य नाम इत् भवति इति अर्थः। अस्तु, अन्ते विद्यमानम् इत्युक्ते यत्र कुत्रापि अन्ते भवति चेत् तत् सर्वम् इत् भवति वा इति चेत् तथा नास्ति। अत्र उपदेशे इति अपरं पदमपि तत्र वर्तते। उपदेशे इत्यस्य उपदेशः इत्यस्य अर्थः भवति आद्योच्चारणम्। अत्र आद्योच्चारणम् इत्युक्ते तत्र विग्रहः द्विधा कर्तुं शक्यते। एकत्र कथं भवति, आद्यानाम् उच्चारणम्। अत्र आद्याः के? शिवः, पाणिनिः, कात्यायनः, पतञ्जलिः, एते आद्याः इत्युक्ते त्रिमुनि व्याकरणं यैः विरचितं ते एव आद्याः भवन्ति। पुनः शिवः अपि आद्यः। किमर्थं? तत्र माहेश्वरसूत्राणि शिवाद् आगतानि इति कारणेन तत्र शिवः अपि तत्र आद्यः भवति। अतः शिवः, पाणिनिः, कात्यायनः, पतञ्जलिः एते आद्याः भवन्ति। आद्यानाम् उच्चारणं, तेषाम् उच्चारणं यत् सर्वं ते उच्चारयन्ति तस्य उपदेश इति नाम्ना ज्ञायते। तत्र अपरः अपि विग्रहः भवति आद्योच्चारणम् इत्यस्य। आद्यं च तत् उच्चारणं च इति कर्मधारयसमासः तत्र भवति। इत्युक्ते यत् सर्वं प्रथमवारम् उच्चारितं तदपि आद्योच्चारणम् इत्येव उच्यते। सो तत्र कथं प्रथमवारम् उच्चारितं, द्वितीयवारम् उच्चारितं तत् कथं ज्ञास्यामः तत्सर्वम् इदानीं तत्र चर्चा मास्तु। अत्र द्विविधा विग्रहः भवति। आद्योच्चारणम्, आद्यानाम् उच्चारणम्, अत्र ऋषीणां प्रथमम् उच्चारणं, द्वितीयम् आद्यं च तद् उच्चारणं च इत्युक्ते प्रथम उच्चारणम्। अत्र उदाहरणं तवतु इति प्रत्ययः भवति। प्रथमं तवतु इति एकवारं प्रथमवारं यत्र पाणिनिः वदति तद् उपदेशरूपेण स्वीक्रियते। द्वितीयवारमपि कुत्रचित् सूत्रेषु तवतु इत्यस्य प्रयोगं कुर्यात्, परन्तु तत्र उपदेशरूपेण न भवति। तथा प्रकारद्वयं वर्तते अत्र आद्योच्चारणस्य अर्थम् अवगन्तुम्। इदानीं तथा वयं पश्यामः बहु कष्टं भवति। तर्हि कुत्र उपदेशम् इति कथं वयं ज्ञास्यामः इति चेत् तत्र लघुकारिका अपि भवति। अत्र धातुसूत्रगणौनादिवाक्यलिङ्गानुशासनम् आगमप्रत्ययादेशा उपदेशा प्रकीर्तिताः। अत्र धातुः, सूत्रं, गणः, उणादि, अत्र गणपाठः, उणादिसूत्रपाठः, पुनः वाक्यं, वार्तिकं, लिङ्गानुशासनम्, एतत् सर्वं वयं पूर्वमेव ज्ञातवन्तः तत्र किम् अस्ति इति। पुनः आगमाः, प्रत्ययाः, आदेशाः, एते सर्वे अपि उपदेशाः इति ज्ञायन्ते। इत्युक्ते यत्र यत्र पाणिनिः आगमं वदति, प्रत्ययं वदति, आदेशं वदति, धातुं वदति, तत् सर्वम् उपदेशः इत्येव भवति। तत्र सर्वत्रापि यः व्यञ्जनवर्णः अन्ते भवति तस्य इत् इति संज्ञा भवति इति अर्थः। सो होप यू आर एबल टू आइडेंटिफाई, यू गेट इट। सो अत्र धातु, सूत्र, गण, उणादि, वाक्य, लिङ्गानुशासनम्, आगम, प्रत्यय, आदेश, all these things are known as upadeshas. In those upadeshas, the last hal varna, so not any letter in the last, only hal varna in the last, that is only the vyanjanam at the last will get the it sanya. So is that clear? I think hope it is clear. So let us see एकम् उदाहरणं वयं पश्यामः। तत्र अत्र धातु, सूत्र, गण, उणादि, तत्र सूत्रम् इति पदं वर्तते। सूत्रम् इत्युक्ते तत्र पाणिनिना विरचितानि सूत्राणि अपि तत्र गृह्यन्ते।
पुनः आद्यानां सूत्राणि शिवान् शिवेन उक्तानि नो चेत् शिवात् प्राप्तानि सूत्राणि अपि तत्र गृह्यन्ते. अत्र शिवात् प्राप्तानि इत्युक्ते माहेश्वरसूत्राणि. अतः माहेश्वरसूत्राणि अपि तत्र गृह्यन्ते. अतः आ इ उन् इति एकं माहेश्वरसूत्रं. तत्र उपदेशः आ इ उन् इति उपदेशः. उपदेशे अन्त्यं हल् इत्युक्ते तत्र नकारः. अन्त्यं हल् नकारस्य इत् इति संज्ञा भवति इति अस्य सूत्रस्य अर्थः. तत्र आ इ उन् इत्यत्र नकारस्य इत् संज्ञा भवति इति चेत् तत्र हलन्त्यम् इति सूत्रस्य प्रसक्तिः अस्ति इति ज्ञातम्. पुनः ऋलुक् इत्यत्र ऋलुक् इति एकं माहेश्वरसूत्रं. तत्र सूत्रम् एतत् सूत्रम् उपदेशः भवति. अत्र अन्तिमं हल् ककारः इत् संज्ञा भवति. पुनः ए ओङ् इत्यत्र नकारः. पुनः ऐ औच् इत्यत्र चकारः. I have a rat इत्यत्र टकारः. एवं सर्वेषु 14 सूत्रेषु अपि अन्तिमवर्णः इत् इति संज्ञया ज्ञायते. सो सम्यक् स्मरन्तु, अत्र इत् संज्ञा विधानमेव भवति, तस्य लोपः न भवति. सो we just identify they are all इत् संज्ञास्. सो इदानीं लघु रूपेण तत्र अन्येषामपि उदाहरणानि एकवारं पश्यामः. तत्र धातु इत्यत्रापि हलन्त्यम् इत्यनेन इत् संज्ञा भवति इति उक्तं. कथम् इति चेत् इण् गतौ इति धातुः. तत्र इण् इति धातुः. तत्र इण् इति उपदेशः. तत्र नकारः अन्ते विद्यते. तत्र हल् वर्णः विद्यते. तस्य इत् संज्ञा भवति. अतः न इति इत् भवति. तत्र एति इति रूपं तत् भिन्नं. पुनः दान् दाने इति धातुः. तत्र पुनः नकारः इत् संज्ञकः भवति. पुनः ओहाक् इत्यत्र ककारः इत् संज्ञकः भवति. ओहाक् त्यागे तत्र जहाति इति रूपं. पुनः नी प्रापणे तत्र नयति इति रूपं. तत्र ञकारस्य इत् संज्ञा भवति. शीङ् स्वप्ने तत्र शेते इति रूपं. तत्र ञकारस्य इत् संज्ञा भवति. Okay, so in all these cases, remember here ohak ityatra o ityasya api it संज्ञा भवति, परन्तु तस्य it संज्ञा विधानं तु अनेन सूत्रेण न भवति. So हलन्त्यम् इत्यनेन तत्र विद्यमानस्य अन्तिम हल् वर्णस्य एव it संज्ञा अत्र भवति. ओ इत्यस्य तत्र अस्माकं कार्यं नास्ति अनेन सूत्रेण. So we are not touching O at all. Though it is a it sanya, it will be removed by another sutra, but this sutra only identifies kakara as a it sanya. So in all these cases, nakara, nakara, kakara, nyakara, nakara. So in all these are identified as it. That's what we have to understand. Astu idanim yatra इत् वर्णः भवति तस्य भिन्न नाम विधानं तत्र भवति. उदाहरणम् इन् इति धातुः. तत्र नकारः इत् संज्ञकः भवति. अत्र नकारः इत् संज्ञा यत्र भवति, नकारस्य इत् संज्ञा यत्र भवति तद् नित् इति ज्ञायते. यत्र नकारः इत् भवति तद् नित्. यत्र तकारः इत् भवति तत् कित्. इत्युक्ते अत्र इण् इति धातुः नित् धातुः इति उच्यते. किमर्थं? तत्र नकारः इत् अस्ति. न प्लस् इत्, नकार प्लस् इत् नित् इति भवति. सो नकार प्लस् इत्, इट् बिकम्स् नित्. सो नकारः इत् यस्य सः नित् इति ज्ञायते. अतः इन् इति धातुः नित् धातुः. दान् इति धातुः नित् धातुः. आहाक् इति धातुः कित् धातुः. नी इति धातुः नित् धातुः. शीङ् इति नित् धातुः. तथैव आ इ उन् इति सूत्रं नित् सूत्रं. पुनः ऋलुक् इति सूत्रं कित् सूत्रम्. ए ओङ् इति सूत्रं नित् सूत्रम् अवगम्यते इति मन्ये. सो वेर् एवर् दट् पर्टिक्युलर् लेटर् गेट्स् इत् संज्ञा, that particular entity is called with the same name like a nit, kit, nit and so on. So tadvateva kakaraha it yatra tat kit iti namna jnayate. So this becomes a visesham to wherever we apply. So here it is nit
Dhatu means the nit is again a pumlinga, it acts like a pumlinga word and it goes with dhatu, nit dhatu. Punaha tatra ayuvu nityatra nit sutram, tatra nit iti napumsakalingam bhavati. So tad bhavantaha janantu. So idanim aparani udaharanani pashyamaha. So agameshu udaharanam pashyamaha. At iti agamaha. At iti agamase udaharanam apatat ityatra akaraha bhavati. Tatra at iti agamaha bhavati. Tatra at iti tit आगमः भवति किमर्थं तत्र टकारः इति किमर्थं टकारः इति टकारः अन्ते वर्तते इति कारणेन पुनः आट् इति अपरः आगमः भवति आट् आगमः अपि कुत्र भवति ऐच्छत् इति रूपम् इच्छति इत्यस्य लङ्लकार रूपम् ऐच्छत् भवति तत्र अडागमः न भवति आडागमः भवति अतः तत्र आट् आगमः टित् आगमः भवति पुनः शुक् इति कश्चन भीषयते इति रूपं तत्र शुक् इति आगमः भवति शुक् आगमः कित् आगमः इति उच्यते पुनः नुम् इति आगमः मित् आगमः सो किमर्थम् अत्र एतेषाम् इत्संज्ञा भवति हल् वर्णः अन्ते वर्तते उपदेशे पुनः अपरम् उदाहरणम् अत्र सुप् इति प्रत्ययः भवति अत्र पित् प्रत्ययः अयं किमर्थं पकारस्य इत्संज्ञा भवति अतः पित् प्रत्ययः महिङ् इत्यत्र वन्दामहे तत्र वन्दामहिङ् तत्र ङकारः इत्संज्ञकः भवति अतः ङित् प्रत्ययः अयं पुनः तुमुन् इत्यत्र नकारस्य इत्संज्ञा भवति उकारस्य न उकारः उच्चारणार्थः नकारस्य इत्संज्ञा भवति अतः नित् प्रत्ययः अयम् औष् इत्यत्र षित् इति प्रत्ययः औष् इति शकारस्य इत्संज्ञा भवति अत्र औष् इत्यनेन अष्टौ इति रूपं भवति अत्र औष् इति आदेशः प्रत्ययः नास्ति अत्र औष् इति अष्टौ इति रूपसिद्ध्यर्थम् औष् इति आदेशः भवति तत्र शकारः इत्संज्ञकः भवति अतः षित् आदेशः अयं षित् आदेशः षिदादेशः इति उच्यते पुनः आङ् तत्र ङकारः इत् पुनः ङित् अत्र उपसर्गः अत्र आदेशः नास्ति आङ् इति उपसर्गः आगच्छति इत्यत्र आ इति श्रूयते खलु तत्र ङकारः आङ् इत्येव उपसर्गः आङ् इत्येव भवति तत्र नकारस्य इत्संज्ञा हलन्त्यम् इत्यनेन भवति पुनः तस्य लोपः इत्यनेन नकारस्य निर्गमनं भवति अतः केवलम् आकारः एव तत्र श्रूयते आगच्छति अत्र आङ् इति ङित् प्रादिः चेत् ङित् उपसर्गः इति ज्ञायते we'll have only 5 minutes break and we will take the questions अनुवृत्तिः तस्मिन् विषये भवान् पुनः करोति वा आमाम् अनुवृत्तिः इत्युक्ते अत्र हल् अन्त्यम् इति पदद्वयमेव वर्तते परन्तु सम्पूर्णं सूत्रस्य अर्थं ज्ञातुं तत्र अन्यानि पदानि अपि अपेक्ष्यन्ते तादृशानि पदानि पूर्वतनसूत्रात् अत्र आनीयन्ते अत्र उपदेश इति एकं पदम् इत् इति अपरं पदम् इमे द्वे पदे पूर्वतनसूत्रात् तत्र आनीयेते अवगम्यते वा तस्य उदाहरणं किमपि एतदेव उदाहरणं सो दिस् अ प्रीवियस् सूत्रम् उपदेश अजननासिके इस् अ प्रीवियस् सूत्रं हलन्तिम् इस् द करेण्ट् सूत्रं सो वी आर् ब्रिङ्गिङ्ग् उपदेश and it from the previous sutra to the halantyam sutra to get the full meaning. That is anuvritti. That's called anuvritti. महोदय अत्र अनुवृत्तिः मध्ये उपदेशे अजनुनासिक इति उक्तवान् अजनुनासिक इत्युक्ते किं महोदय तद् वयम् उपदेशे अजनुनासिके सूत्रपठनवेलायां ज्ञास्यामः so that time we will know what is ajanunasikah but now we are taking only 2 words from there. अस्तु धन्यवादः हरि ओम् महोदय अत्र उपदेशे अन्त्यं हल् इत् अत्र अन्त्यम् इति हल् इत्यस्य विशेषणं भवति वा आम् आम् अस्तु महोदय that can you put the last box you had about that starting with that sum okay yes last this one that the last one ang nitya I understood what is that pradihi अत्र आङ् इति उपसर्गः तस्य आङ् इत्यस्य so it actually falls under the category of upasarga it also falls under the category of pradi it's also called as pradi. I don't understand that please explain that. No we don't it's again a sanya here it's again a pradi is a sanya like
Sorry? Which is the upasarga in that? Ang is upasarga. Agachati, that A is right. That A is ang. Okay, then upasarga will also have it, is it? Yes, yes. That's also told by Panini, right? Anything with these which are upadeshas, which are told by Panini or any of those sadhyas, they are all upadeshas and all of them will have the teeth. So that's why I gave examples of all the categories. Okay, but normally upasarga will precede a word, I mean a part of the word, say the root or something. Then how will the it come in between? No, it's not in between. For upasarga, this is at the end. Upasarga alone, if you take ang as upasarga, then akara is at the end. Oh, so it gets. Reflect the upasarga. The joining happens after you. No, wait. The joining happens after you do the Vyakarna Karyam. But before you do Vyakarna Karyam, you just have upasarga as an individual entity. Okay. So every upasarga will have one it also? No, not every, but only one ang is one such example. For others like upa, para, they are all, they do not have any it sanya. Prati and all that don't have? No, Prati doesn't have. Because you are directly hearing, right? Prati gacchati, you are completely having that purna rupam shruyate tatra. Okay. And what is pradi? Pradi is pra, para, apara. So sorry. Pra, para. So there are these are the starting with pra. I understood. Thank you. Dhanyavada. Yeah, sir, in this Karika, Unadi is written. What is meant by Unadi? Unadi Sutrani. I think we covered in the beginning, right? There are again Upangas is there for Vyakaranam, like Dhatu Pata, Unadi Pata and others. So there the Unadi comes. Okay, so if this is then it will become that. So Sup is a Pit Sutram. No, I didn't get what is. No. See, the names given in the braces, they are just sometimes the Paninikara says, Sutrakara says that for all the Pit Pritiyas you do this particular action. Okay, how do you identify what are Pit now? The Yatra Pakaraha Itsanya Bhavati Saha Prityaha Pit Prityaha Tatra Etat Karyam Karotu. So it is just an introduction to that terminology called Pit, Nit and so on. And similarly, Ayuvun itetra nakaraha it tatha tatra nit iti sutram. Tasya Ayuvun itepi vadamaha nit maheshwarasu nit sutram iti vadamasi ta Ayuvun itepi bhavati lan itepi bhavati lan itetrapi nakaraha it. Ataha maheshwara sutreshu nit sutram dvayam bhavati. Ajanu nasikaha artaha kim mahodaya? Agre nyasyamaha. So yada vayam upadesha ajanu nasikai patamaha tadanim nyasyamaha. Yeah, thank you. Namaste, sir. Namaste. अत्र उपदेशः इति एकवारमपि उपदेशः लौकिक अर्थं नास्ति किल? लौकिक अर्थवत्येव भवति. अत्र उपदेशः इत्युक्ते पाणिनि कात्यायन पतञ्जलिभिः यत् सर्वम् उक्तं तद् उपदेशः इति नाम्ना ज्ञायते. नाम्ना ज्ञायते. धन्यवादः. अस्तु. नमो नमः. नमः. अनुवृत्तिः इत्युक्ते सूत्रे यानि सर्वाणि पदानि सन्ति सर्वाणि पदानि उपयुज्यते इति नास्ति वा? पदमेकं नो चेत् पदद्वयमेव स्वीकृत्य अनुवृत्तिः भवति एवं वा? न, अनुवृत्तिः इत्युक्ते पूर्वतनसूत्रात् किमपि आनीयते चेत् सः भावः एव अनुवृत्तिः. If you bring anything, it may be a one pada or two pada, it may be entire sutram, it doesn't matter. If you bring something from the previous sutra to make the current sutra complete and make the understanding, then that is called anuvritti. So in few cases, for example, in the Adhikara Sutrams, if you take Adhikara Sutrams, Adhikara Sutrasya Swayam Karyam Kimapi Nasti. The Sampurnam Adhikara Sutram Anuvartate. The entire Adhikara Sutra will get repeated. Yeah, Astu. Sir, can you explain me this Pradihi Nit Sutram? What is that? It's an example or what? No. Nit iti upasargaha. Atra ang iti upasargaye.
ङकारः इत् भवति अतः आङ् इति उपसर्गस्य अपरं नाम भवति ङित् इति किमर्थं ङकारः तत्र इत् इति अत्र आङ् इति उपसर्गः अपि भवति प्रादिः इत्यपि भवति उपसर्गः इत्युक्ते यत्र क्रियया सह यत्र युज्यते उदाहरणम् आगच्छति तत्र उपसर्गः इति उच्यते पुनः आ हिमालयं तत्र प्रादिः तत्र उपसर्गः नास्ति आ प्लस् हिमालयं आ हिमालयम् इति वदामः तत्र आङ् इति उपसर्गः नास्ति तत्र प्रादिः इति उच्यते किमर्थं प्रा परा इत्यादि अत्र इट्स् नाट् उपसर्ग देयर आर् सेट ऑफ prefixes so those prefixes are actually called as pradi. Okay, we have some system for that also. Yes. Now pradi is a regular all list of all upasargas are actually called as pradi, but upasarga, the term upasarga we use only when we attach to the kriya padam. In other cases it is just a pradi. That's why it's called pradi samasa, because it's a himalayam and upanetram, all these are actually pradi samasa. Okay, yeah. And one more question, sir. In Upadesha, you told it is whatever was said by Shiva and Panini, etc. Right? So, what exactly we mean by that? Only the Maheshwara Sutrani, or what and all cover in that? When we that's what this karika covers. Dhatu sutra gana dhatu pata sutra pata gana pata unadi sutra pata vakyam, that is vartikam, linganushasnam, agamaha, pratyaya, adeshaha. So all these are actually called as upadeshas. Okay, in this upadesham, whenever we see halanta endings, this nit it sutram will apply there, right? Correct, yes. Okay. Yes, thank you. Yeah. हरि ओम् महोदय. महोदय एक्चुअली पित् इत्युक्ते सुप् मध्ये पकारस्य इत्संज्ञा भवति पित् इति आगच्छति तदनन्तरं in one letter in one word there'll be one letter only will be itsanya, or there'll be more than one. If more than one means what it is called? If no, okay, let's take example of lep. Okay, there's lakara it and pakara it, right? So lep iti pratyayah, lit pratyayah api bhavati, pit pratyayah api bhavati. So there are two names for lep because it has lit also, it has lakara also it and pakara also it. So lit api bhavati, so pit api bhavati. We can say both also. Yes. So when somebody when Panini says that this particular rule applies for all the lit pratyayas, then lep will come in. And if he says this particular rule applies for all the pit pratyayas, then lep will also come, sup will also come. Okay, you are getting it right. Okay. Yeah, this is just Panini made his own way of giving the names actually to group certain things. Yeah, astu. Okay, ma'am. Understood, ma'am. धन्यवादः. हरि ओम् महोदय. This was made out. पित् इत्युक्ते अन्ते पकारः आगच्छति चेत् ल्यप् सुप् सर्वमपि पित् प्रत्ययः, पित् सूत्रं, करेक्ट्? पित् सूत्रं न, ल्यप् इति पित् प्रत्ययः, पुनः सुप् इति पित् प्रत्ययः. All pratyayas. And but aush, that I am not clear, Modi. Adesha, shit pratyaya, shakara. No, aush itself is an adesha, and this adesha, the other name of this adesha is shit adesha, because shakara is it there. So the shakara is removed. Shit adesha. Yes. It's not removed. Again, remember, when you are using should be careful. It's not removed. It is just identified as it. That's why it's called shit. It's still not removed. No, it's not clear about the last sentence. I'm saying this is not removed. This is just identified as it. From this sutra itself, it gets the name of shit because it is identified as shit. Identified as it, so we get the shit name. So we are not removing it anymore. The next sutra will come in and we'll remove it. Astu, dhanyavadah. Vayam agrimakakshayam milishyamah.